ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युस्तन्नमामि गजाननम्। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। श्रीगुरुभ्यो नमः। अकारान्तः पुल्लिङ्गः कृष्णशब्दः। कृष्णः कृष्णौ कृष्णाः। हे कृष्ण हे कृष्णौ हे कृष्णाः। कृष्णं कृष्णौ कृष्णान्। कृष्णेन कृष्णाभ्यां कृष्णैः। कृष्णाय कृष्णाभ्यां कृष्णेभ्यः। कृष्णात् कृष्णाभ्यां कृष्णेभ्यः। कृष्णस्य कृष्णयोः कृष्णानां। कृष्णे कृष्णयोः कृष्णेषु।